ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु रक्ताद्यर्थकप्रकरणे भवामः। अस्य प्रकरणस्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। तस्मिन् सप्तमे पाठे वयं सर्वादौ सूत्रं पठितवन्तः उदश्वितोऽन्यतरस्याम् इति। तत्र च अस्माभिः नाम उदश्वित् इत्यस्मात् सूत्रात् तत्र नाम संस्कृतं तेन संस्कृतम् इत्यस्मिन् अर्थे तत्र प्रत्ययः पठितः एवं किल। नाम यथाविहितः प्रत्ययः भवति इति पठितं। नैव यथाविहितः न, ददनष्ठक् इत्यस्मात् ठक् प्रत्ययः आगच्छति, अतः विकल्पेन प्रत्ययद्वयम् एतेन सूत्रेण भवति इति पठितं। नाम ठक् भवति, पक्षे अण् अपि भवति। आम्, अस्य सूत्रस्य उदाहरणानि दृष्टानि। ततः इसुसुक्तान्तात् कः इति सूत्रं दृष्टं। नाम इसन्तम् उसन्तम् उकन्तम् उगन्तं तान्तं च यद्भवति तस्मात् परस्य ठ इत्यस्य कादेशः भवति इति अस्माभिः तत्र पठितं। विशेषेण तत्र उदश्वित् इति शब्दस्य रूपसिद्धिः अपि दृष्टा। नाम उदश्विति संस्कृतः औदश्वित्कः भवति, पक्षे औदश्वितः इत्यपि भवति इति। तत्र विशेषेण इसुसुक्तान्तात् कः इत्यस्मिन् सूत्रे विचारः कृतः यत् इसुसोः इति प्रातिपदोक्तयोः ग्रहणमेव भवति, प्रतिपदोक्तयोः एव ग्रहणं भवति। तेन लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणमिति कृत्वा लाक्षणिकः यः आशिस् इति शब्दः अथवा उस् इति शब्दः, तस्मात् तु तत्र नाम ठकारस्य इकादेशः, ठकारस्य कादेशः न भवति, अपि तु ठ इत्यस्य इकादेशः एव भवति इति अस्माभिः तत्र पठितं। ततः परमेकं वार्तिकं दोष उपसङ्ख्यानम् इति पठितं। तत्र नाम दोष इति शब्दादपि बाहुवाचकः यः शब्दः, ततः परतः अपि ठकः तत्र कादेशः भवति, तद् दौष्कः इति रूपम् अस्माभिः साधितं। तदनन्तरं सूत्रं पठितम् अस्माभिः क्षीराढ्ढञ् इति। तत्र संस्कृतम् इत्यस्यैव सम्बन्धः भवति, भक्षाः इत्यस्य न भवति इति प्रतिपादितं। तेन यवाग्वामपि क्षैरेयी इति रूपं सिद्धं भवति। नाम क्षैरेयी यवागूः एषा, एवं रीत्या तत्र रूपं सिद्धं भवति इति अस्माभिः पठितं। तदनन्तरं सूत्रं पठितम् अस्माभिः सास्मिन् पौर्णमासीति इति। सा पौर्णमासी अस्मिन् मासे अस्ति अथवा अस्मिन् कालविशेषे अस्ति। सः कालविशेषः तत्र उक्तः भवति अत्र अस्मिन् अर्थे तत्र प्रातिपदिकात् यथाविहिते प्रत्यये कृते। अतः तत्र अस्माभिः पौषी पौर्णमासी अस्मिन् इति पौषः मासः इति पठितं। तत्र इति ग्रहणशब्दात् इति इत्यस्मात् तत्र संज्ञार्थः गम्यते इति भाष्ये यथा उक्तं तथा भाष्यस्य मतम् अस्माभिः तत्र पुरस्कृत्य इति इत्यस्य शब्दस्य संज्ञायाम् इति अर्थः गृहीतः। एवमेव मघाभिर्युक्ता पौर्णमासी माघी सा यस्मिन् सः माघो मासः, एवमेव फाल्गुनः मासः इत्यादीनि उदाहरणानि व्याख्यायाम् इतोपि दृष्टानि। ततः संज्ञायाम् इति कुतः उक्तम् इति चेत् पौषी पौर्णमासी अस्मिन् 15 रात्रे
अत्र पञ्चदशरात्रस्य संज्ञाविशेषः न गम्यते इति कृत्वा प्रकृते पौषीपौर्णमासी यस्मिन् पञ्चदशरात्रे तत्पञ्चदशरात्रं पौषं पञ्चदशरात्रं भवति इति वक्तुं नैव शक्यते, असाधुः सः प्रयोगः। अतः पौषीपौर्णमासी अस्मिन् पञ्चदशरात्रे इति वाक्यत्वेन एव व्यवहारः कर्तव्यः इति एतावान् विषयः अस्माभिः गतपाठे पठितः। एवं च तत्र तद्धितप्रकरणस्य रक्ताद्यर्थकप्रकरणस्य तत्र सप्तमः पाठः एषः अस्माकं गतपाठः आसीत्। अधुना तावत् अष्टमः पाठः अस्य रक्ताद्यर्थकप्रकरणस्य अस्माभिः आरभ्यते, तस्य आरम्भः क्रियते। तत्र अष्टमे पाठे वयम् अधुना अग्रिमं सूत्रं पठामः। तत् सूत्रं भवति एवम्। तत्र आग्रहायण्यशुद्धाढ्ढक् इति सूत्रस्य आदौ तत्र पदच्छेदः द्रष्टव्यः। अस्मिन् सूत्रे द्वे पदे स्तः। प्रथमं पदं तावत् आग्रहायण्यश्वत्थात् इति भवति। द्वितीयं पदं ठक् इति भवति। तत्र नाम आग्रहायण्यश्वत्थात् इति प्रथमे पदे समाहारद्वन्द्वः भवति। तत्र आग्रहायणी च अश्वत्थश्च आग्रहायण्यश्वत्थं तस्मात् आग्रहायण्यश्वत्थात् एवं विग्रहः क्रियते। समाहारद्वन्द्वसमासः च अत्र भवति। समीचीनं। प्रकृते सास्मिन् पौर्णमासीति इति समग्रमपि सूत्रमनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अत्र लभ्यते। ततः मूले तावत् साक्षात् उदाहरणमेव दत्तं। व्याख्याता तत्र सूत्रार्थं कथयन् अस्ति। अतः व्याख्यातारं पश्यामः। किं कथयति पश्यन्तु। पूर्वसूत्रविषयो नाम सास्मिन् पौर्णमासीति आग्रहायणी शब्दात् अश्वत्थशब्दात् च ठक् स्यात् इति सूत्रस्य अर्थः इत्यर्थः। एतमेव सूत्रार्थं वयम् एवमपि वक्तुं शक्नुमः सरलतया। पौर्णमासी समानाधिकरणाभ्यां प्रथमासमर्थाभ्याम् आग्रहायणी अश्वत्थशब्दाभ्यां नाम आग्रहायणी इत्यस्मात् शब्दात् अश्वत्थ इत्यस्मात् च शब्दात् सप्तम्यर्थे ठक् इति प्रत्ययः भवति। समीचीनं। तर्हि तत्र कथयति व्याख्याता अणोपवादः इति। अणोपवादः अर्थात् अणः अपवादः एषः वर्तते। नाम तदेव उत्सर्गतया विहितः यः अण् तम् अणं प्रपाद्य अयं ठक् इदानीम् अत्र आरब्धः ठक् अत्र प्रवर्तते इत्यर्थः। हायनमिति तत्र हायनमिति संवत्सरः इत्यर्थः। कुत्र मूले उक्तं खलु। उपरि पश्यन्तु उदाहरणम्। अग्रे हायनम् अस्याः इति आग्रहायणी इत्युच्यते। नाम यस्याः अग्रे इदानीं हायनम् अर्थात् संवत्सरः वर्तते। हायनम् इत्यस्य अर्थं कथयति संवत्सरः इत्यर्थः। तत्र प्रमाणमपि ददाति। संवत्सरशब्दः हायनः अस्त्री इत्यमरः इति अमरकोशे तथा लिख्यते। प्रमाणं ददाति। नाम संवत्सरार्थे हायनशब्दः प्रयुज्यते इत्यर्थः। अग्रे कथयति यस्याः ऊर्ध्वं संवत्सरस्य आरम्भः
सा पौर्णमासी आग्रहायणी इत्यर्थः। अर्थात् यस्याः नाम इदानीं या पौर्णमासी वर्तते अधुना अस्ति, इदानीं तस्याः पौर्णमास्याः समाप्तिकालादनन्तरं संवत्सरारम्भः भविष्यति। अतः सा आग्रहायणी पौर्णमासी इत्युच्यते। कथयति तर्हि आग्रहायणेति स्यात् इत्यतः आह अस्माभिः रूपं साधनीयमस्ति। किम्? आग्रहायणी इति रूपं साधनीयमस्ति। तर्हि तत्र उच्यते नाम तत्र शङ्क्यते तर्हि स्त्रीलिङ्गे आग्रहायण इति शब्दात् तत्र प्रत्ययः टाप् भवेत्, अदन्तत्वात् टापः प्रसक्तिः स्यात्, एवं खलु? तर्हि तत्र उच्यते टाप् न भवति प्रकृते अत्र प्रज्ञादेः आकृतिगणत्वात् अण भवति। नाम अयं यः अण अस्ति सः अण नाम प्रकृते अण स्वार्थिकः अण एषः वर्तते। किं? प्रज्ञादिभ्यश्च इत्यादिना तत्र यः अण क्रियते सः स्वार्थिकः अण भवति। नाम यस्मात् प्रातिपदिकात् सः अण विधीयते सः तस्य प्रातिपदिकस्य अथवा तस्य शब्दस्य यः अर्थः भवति तस्मिन् एव अर्थे सः अण विधीयते इत्यर्थः। तर्हि प्रकृते आग्रहायण इति शब्दः यः सिद्धः तस्मात् शब्दात् आग्रहायण इत्यस्मिन् एव अर्थे अण प्रत्ययः भवति इति। समीचीनम्। अण्णन्तत्वात् तत्र पुनः आग्रहायण नैव आग्रहायण इत्यस्मादपि पूर्वम् अग्रहायण इति भवति वा इति। यस्याः ऊर्ध्वं नैव यस्याः ऊर्ध्वं संवत्सरस्य आरम्भः सा पौर्णमासी आग्रहायणी इत्यर्थः इत्युक्तम्। अस्तु, कथयति तर्हि आग्रहायण इति स्यात्। अस्तु तर्हि आग्रहायण इति प्रयुज्येत कथं तत्र नाम आग्रहायणी इति ई कुतः श्रूयते सः विचारः अत्र प्रचलति। तर्हि तत्र उच्यते आग्रहायन इति शब्दात् अथवा आदौ तु अग्रहायन इत्येव भवति। अग्रे हायनं यस्याः इति बहुव्रीहि खलु कृतम्, अतः अग्रहायन इति भवति। तर्हि अग्रहायन इति मूलशब्दः सिद्धः भवति बहुव्रीहौ। तर्हि ततः स्त्रियां टापाभाव्यम् इत्युच्यते। तर्हि अग्रहायना इति भवेत्। अणत्वविषये अपि अग्रे वक्ष्यते, अणत्वमपि अत्र भवति, परन्तु तत्र उच्यते प्रज्ञादित्वात्। नाम प्रज्ञादिगणे अस्य सूत्रस्य अस्य शब्दस्य पाठं मत्वा अथवा दृष्ट्वा ततः अस्मात् शब्दात् अग्रहायन इत्यस्मात् शब्दात् स्वार्थे अणप्रत्ययः वक्तव्यः इत्यर्थः। अतः अग्रहायन आदिवृद्धिः भवति। आग्रहायन आग्रहायन पुनः तत्र नाम प्रज्ञादित्वात् तद् अणतु कृतः एव। अण्णन्तत्वात् टिड्ढाणे द्वयस्य मात्र च तैः ठक्टैङ्कैङ्कोरपः इत्यनेन सूत्रेण तत्र अण्णन्तत्वात् ङी प्रत्ययः भवति। अतः आग्रहायण इ नकारोत्तरप्रतीयः नकारः तस्य लोपः भवति यस्येति च इत्यनेन सूत्रेण। अतः आग्रहायन इ मेलनेन आग्रहायनी इति रूपं तत्र सिद्धं भवति। तर्हि तत्र कथयति मूले एव प्रज्ञादेः आकृति क्षन्तव्यः पूर्वपदात् संज्ञायाम् इति णत्वम्। पूर्वपदात् संज्ञायामगः अनेन सूत्रेण अणत्वं भवति। इदं च सूत्रम् अस्माभिः पूर्वं पठितम् अस्ति। शूर्पणखा इत्यादीनां रूपाणां तत्र सिद्धिः अपि कृता वर्तते। अतः पूर्वपदात् संज्ञायामगः इत्यनेन सूत्रेण तत्र अण इति प्रत्ययः क्षन्तव्यः अणत्वं भवति। एवं खलु? तर्हि आग्रहायणी इति रूपं सिद्धं भवति। सम्यक्। एषा काचित् पौर्णमासी वर्तते। का पौर्णमासी वर्तते इति अस्माभिः दृष्टमेव। नाम तत्र
अग्रे हायनम् अर्थात् संवत्सरारम्भः भवति यस्याः सा अग्रे कथयति तत्र नाम प्रज्ञादिभ्यश्चिति स्वार्थे अणि टिड्ढाणे इति ङीपित्यर्थः अयं विषयः अस्माभिः स्फुटीकृतः। तर्हि तत्र रूपं किं साधनीयं तद् मूले उक्तमस्ति पश्यन्तु आग्रहायणी पौर्णमासी अस्मिन् इति आग्रहायणिको मासः इति नाम यस्मिन् मासे तत्र आग्रहायणी इति इत्याख्या पौर्णमासी भवति सः मासः आग्रहायणः मासः भवति इत्यर्थः। समीचीनम्। इदानीं व्याख्याता अग्रे कथयति अश्वत्थ इति मूले उच्यते नैव तत्र आग्रहायणः मासः इति रूपं नास्ति आग्रहायणिको मासः इति रूपम् अस्ति। सम्यक् मया एव अशुद्धमुक्तं तत्र परिष्कर्तव्यम्। आम् तर्हि तत्र आग्रहायणी इत्यस्मात् शब्दात् तन्नाम ठक् प्रत्ययः भवति। केन आग्रहायण्यश्वत्था ठक् इत्यनेन सूत्रेण अतः आग्रहायणी ठक् ठक् कित् वर्तते अतः पर्जन्यलक्षणप्रवृत्त्या आदिवृद्धिः भवति। आग्रहायण ठकारस्य इकादेशः आग्रहायण इक भत्वा क्षन्तव्यः आग्रहायणी इति ईकारान्तात् खलु ठक् कृतः अस्माभिः आग्रहायणी इक भत्वात् ईलोपः आग्रहायण इक मेलनेन आग्रहायणिका सुप्रत्ययः सुस्य रुत्वे विसर्गे सति अथवा सन्धौ तत्र सु इत्यस्य रुत्वम् उत्वं गुणः आग्रहायणिको मासः इति तत्र रूपं भवति सिद्धम्। समीचीनम्। अस्तु इदानीम् अग्रिमं रूपं प्रति आगच्छामः। तत्र उच्यते अश्वत्थेन इति कथयति व्याख्याता मूले पश्यन्तु अश्वत्थेन युक्ता पौर्णमासी अश्वत्थेन युक्ता पौर्णमासी अश्वत्थः तत्र पुंसि व्यवहारः अस्ति पश्यन्तु तत्र किञ्चित् अवधानं कर्तव्यमस्ति अस्माभिः। तत्र कथयति नाम या पौर्णमासी अश्वत्थेन युक्ता भवति तादृशपौर्णमास्याः नाम वर्तते अश्वत्थः इति पुंसि वर्तते एवं खलु। अग्रे मूले कथयति निपातनात् पौर्णमास्यामपि लुपु इति। अस्तु पश्यामः किं कथयति अश्वत्थेन इति कथयति अश्विनी नक्षत्रेण इत्यर्थः। अश्वत्थ इति कथयति नक्षत्राणः लुबविशेषे इति लुबिति भावः इति। तत्र अश्वत्थ इत्यस्मात् शब्दात् नक्षत्रेण युक्तः कालः इत्यनेन तत्र अणप्रत्ययः भवति। नाम अश्वत्थनक्षत्रेण युक्तः कालः यस्यां पौर्णमास्याम् आदौ अस्मिन् अर्थे खलु रूपसिद्धिः कर्तव्या। यथा गत उदाहरणे पश्यन्तु आग्रहायणी इति आदौ साधितं ततः आग्रहायणी इत्यस्मात् सास्मिन् पौर्णमासीति इत्यस्मिन् अर्थे अस्माभिः ठक् प्रत्ययः विहितः। तर्हि सा नाम सा पौर्णमासी या अत्र अश्वत्थः इति शब्देन इति पदेन उच्यमाना वर्तते। अत एव विग्रहः तत्र क्रियते अश्वत्थेन युक्ता पौर्णमासी अश्वत्थः इति भवति आदौ एवमुच्यते। तर्हि तत्र अश्वत्थशब्दात् नक्षत्रेण युक्तः कालः इत्यनेन यः अणविधीयते
तस्य लुबविशेषे इत्यनेन लुब् भवति। सम्यक् किमवशिष्यते? अश्वत्थ इत्येव अवशिष्यते। एवं खलु? तर्हि अग्रे कथयति अश्वत्थ ननु विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रीभ्यः इति निर्देशनेन पौर्णमास्यां लुबविशेषे इति इत्यस्य अप्रवृत्तेः उक्तत्वात् कथमिह लुब् इत्यतः आह। निपातनात् पौर्णमास्यामपि लुब् इति भावः। एवं किल? तत्र प्राक्तनं प्रसङ्गं भवन्तः स्मरेयुः। तत्र इदमेव खलु अस्माभिः प्रतिपादितं। किं पश्यन्तु, विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रीभ्यः इति निर्देशेन पौर्णमास्यां लुबविशेषे इत्यस्य अप्रवृत्तिः भवति। अत एव तत्र पौषी पौर्णमासी, फाल्गुनी पौर्णमासी, कार्तिकी पौर्णमासी, चैत्री पौर्णमासी इत्यादीनि उदाहरणानि साधितानि खलु। नाम लुपः प्रवृत्तिः तत्र न भवति, अविशेषे सत्यपि इत्युक्तम् आसीत् खलु। तर्हि प्रकृते अश्वत्थशब्दात् कथं लुब् भवति? न चायं श्रवणशब्दः। श्रवणशब्दविषये तु अस्माभिः विशेषः तत्रैव पठितः, श्रवणा इति। तर्हि प्रकृते नक्षत्राणः लुप् कथं? तर्हि तत्र उच्यते निपातनात् पौर्णमास्यामपि इति लुप्, पौर्णमास्यामपि लुबिति। निपातनं क्व निपातितम्? आग्रहायण्यश्वत्थात् इत्यत्र अश्वत्थ इति शब्दप्रयोगः ज्ञापकः भवति निपातनस्य। कथयति तथा च पौर्णमास्यां लुब् नेति ज्ञापनम् एतद्व्यतिरिक्तविषयमिति भावः। नाम पौर्णमास्यां गम्यमानायां लुब् न भवति, यथा पौषी फाल्गुनी चैत्री इत्यादीनि। इति यज्ञापनं तद् एतदतिरिक्तमेव वर्तते। अर्थात् अश्वत्थशब्दविषये तज्ज्ञापकं नैव उपतिष्ठते इत्यर्थः। निपातनवशादेव तत्र प्रकृते अणः लुबविशेषे इत्यनेन लुप् मन्तव्यः इत्यर्थः। अस्य विषयस्य अवगमनाय लुबविशेषे इति सूत्रस्थः विचारः अस्माकं सम्यक् स्पष्टः स्यात्। ततः अत्र पूर्णतया अवगमनं विना क्लेशं भवितुम् अर्हति, क्लेश एव न भवति। अस्तु, अग्रे उच्यते तथा च पौर्णमास्याम् अस्तु एतदुक्तं। एषः तु अग्रिमं सूत्रम् आरभते। अस्माभिः तु रूपसिद्धिः कर्तव्या। तर्हि रूपं किम्? रूपं तत्र इदमेव, किम्? आश्वत्थिकः इति। तर्हि कथमत्र विग्रहः कथं कर्तव्यः? अश्वत्थः पौर्णमासी यस्मिन् मासे सः आश्वत्थिकः मासः। आग्रहायण्यश्वत्थात् ठक् इत्यनेन सूत्रेण तत्र ठक् इति प्रत्ययः अश्वत्थशब्दात् भवति इत्यर्थः। एवं किल? अतः अत्र विग्रहे किञ्चित् वैचित्र्यं वर्तते। अतः प्रकृते तद् आदौ अश्वत्थेन युक्ता पौर्णमासी अश्वत्थः इति, नाम अस्ति सा पौर्णमासी, परन्तु तस्याः नाम पुल्लिङ्गे अस्ति अश्वत्थः। कुतः? लुबविशेषे इत्यनेन लोपः भवति अतः। कथयति निपातनात् पौर्णमास्यामपि लुप्, नाम पौर्णमास्यर्थे गम्यमाने अपि प्रकृते लुप् भवति इति। कस्य? नक्षत्रेण युक्तः कालः इति अस्माभिः अधुनैव विस्तरेण चिन्तितम्। एवं किल? तदा तदेव अत्र यः विग्रहः कर्तव्यः तत्र अवधानम् अवश्यं कर्तव्यं। नाम
अश्वत्थः इत्याख्या पौर्णमासी अस्ति यस्मिन् मासे सः मासः आश्वत्थिकः इति। तर्हि अश्वत्थ इत्यस्मात् शब्दात् ठक् प्रत्ययः केन आग्रहायण्यश्वत्थाट्ठक् अश्वत्थ ठक् कित्वात् आदिवृद्धिः आश्वत्थ ठ इकादेशः आश्वत्थ इक भत्वात् थकारोत्तरवर्तिनः अकारस्य लोपः आश्वत्थ इक आश्वत्थिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति आश्वत्थिकः इति प्रयोगः भवति तत्र सिद्धः। समीचीनम् इति एतावानेव च विशेषः अस्मिन् सूत्रे वर्तते। किञ्चित् प्रयोगेषु विग्रहादिषु वैचित्र्यम् अस्ति, परन्तु सर्वान् नियमान् यदि आरम्भात् सम्यक् स्मरामः तर्हि तद्वैचित्र्यम् अपगतं भवति। पठितं च विषयं पौर्वापर्यसम्बन्धपूर्वकं बुद्धौ स्थापयामः तर्हि तद्वैचित्र्यम् अपगतं भवति इत्यर्थः। समीचीनं भवतु इति एतावान् विशेषः एतत् सूत्रगतः आसीत्। अधुना वयम् अग्रिमं सूत्रं प्रविशामः। तत्र अग्रिमं सूत्रं भवति विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रीभ्यः इति। तदिदञ्च सूत्रम् अस्माभिः ज्ञापकत्वेन पूर्वं श्रुतम् अस्ति। लुबविशेषे इति सूत्रपठनवेलायाम् अस्य सूत्रस्य श्रवणम् अस्माभिः कृतमासीत्। एवं खलु? तथापि अत्र अधुना अस्य सूत्रस्य अर्थपूर्वकं चिन्तनं क्रियते प्रसङ्गानुरोधेन च। तत्र विभाषा इति प्रथमं पदम् अस्ति, प्रथमाविभक्तेः एकवचनान्तं। ततः फाल्गुनी श्रवणा कार्तिकी चैत्रीभ्यः इति तत्र पञ्चमी विभक्तेः बहुवचनान्तं रूपं भवति। एवं किल? फाल्गुनी च श्रवणा च कार्तिकी च चैत्री च। फाल्गुनी श्रवणा कार्तिकी चैत्र्यः ताभ्यः फाल्गुनी श्रवणा कार्तिकी चैत्रीभ्यः एवं रीत्या अत्र विग्रहः कर्तव्यः। सम्यक्। एवञ्च प्रकृते किं किम् अनुवर्तते तत् पश्यामः। आम्, फाल्गुनी श्रवणा कार्तिकी चैत्रीभ्यः इत्यत्र इतरेतरयोगद्वन्द्वः भवति इति भवद्भिः विग्रहं श्रुत्वैव ज्ञातं स्यात्। आम्, प्रकृतसूत्रं प्रति गतसूत्रात् अर्थात् आग्रहायण्यश्वत्थाट्ठक् इत्यस्मात् सूत्रात् ठक् इति अनुवर्तते। ततश्च सास्मिन् पौर्णमासीति इति तु समग्रोऽपि अत्र सर्वमपि सूत्रम् अत्र अनुवर्तते। ततः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि प्रकृते लभ्यते। ततः तत्र अस्माभिः किं कथयति व्याख्याता इति द्रष्टव्यम्। कथयति एभ्यष्ठग्वेति अर्थात् मूले उक्तं खलु एभ्यष्ठग्वा स्यात्। कथयति सास्मिन् इत्युक्तविषये इति शेषः नाम सास्मिन् पौर्णमासी अर्थात् सा पौर्णमासी अस्मिन् अस्ति इत्यस्मिन् अर्थे एतेभ्यः शब्देभ्यः अपि अर्थात् फाल्गुनी श्रवणा कार्तिकी चैत्री इत्येतेभ्यः शब्देभ्यः अपि तत्र ठग् प्रत्ययः विकल्पेन भवति। मम हस्ते यत् पुस्तकमस्ति तत्र टग् इति जातमस्ति अल्पप्राणं। तत्र तस्य महाप्राणत्वम् अस्माभिः लेखन्या अङ्कन्या वा कल्पनीयम्। अस्तु, तर्हि एभ्यष्ठग् वा अग्रे कथयति पक्षे अण् नाम पक्षे अणप्रत्ययोऽपि भवति इत्यर्थः। एवं खलु?
तर्हि गतसूत्रम् अणः अपवादः आसीत्. किं सूत्रम्? आग्रहायण्यश्रद्धा ठक्. एतत्तु एतेन विधीयमानः ठक् अणः अपवादः भवति, परन्तु विकल्पेन, अर्थात् विभाषा इत्युक्तम्. अतः एकस्मिन् पक्षे अण, अपरस्मिन् पक्षे एकस्मिन् पक्षे ठक्, अपरस्मिन् पक्षे च अण भविष्यत्येव इत्यर्थः. समीचीनं. तर्हि तत्र कथयति व्याख्याता, फाल्गुनिकः फाल्गुनो वा मासः इति. मूले तत्र उक्तं फाल्गुनिकः फाल्गुनो वा मासः इति उदाहरणं दत्तं खलु. एकस्य उदाहरणस्य रूपसिद्धिः क्रियते चेत् सर्वमपि ज्ञातं भवति. फाल्गुनिकः अथवा फाल्गुनः इत्यस्य अर्थं कथयति. तत्र व्याख्याता कथयति, फाल्गुनी पौर्णमासी अस्मिन् इति विग्रहः. नाम एतस्मिन् विग्रहे, नाम अयं विग्रहः कुतः? सास्मिन् पौर्णमासीति इति अर्थस्य आग्रहकारणात्, तस्य अनुवर्तनम् अस्ति खलु अत्र, अतः. तर्हि फाल्गुनी इत्यस्मात् शब्दात् ठक् प्रत्ययः. पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः फाल्गुनी ठस्य इकादेशः फाल्गुनी इका भत्वात् ईलोपः फाल्गुन इक फाल्गुनिक. सुप्रत्ययः सस्य ऋत्विसर्गे सति फाल्गुनिकः इति तत्र एकः प्रयोगः सिद्ध्यति ठकः पक्षे. यत्र ठक् न भवति, अण एव भवति, तत्र तु फाल्गुनी अण. आदिवृद्धिः अलोपः फाल्गुन अफाल्गुन. सुप्रत्ययः सस्य ऋत्विसर्गे सति फाल्गुनो मासः इति तत्र उच्यते. फाल्गुनी पौर्णमासी यस्मिन् मासे भवति सः मासः फाल्गुनः मासः इत्युच्यते, अथवा फाल्गुनिकः मासः इत्युच्यते. ततः व्याख्याता कथयति अग्रे, एवं श्रावणिक इत्यादि अपि भवति इति. तर्हि कथं तत्र विग्रहः? तत्र श्रवणा पौर्णमासी अस्मिन् इति विग्रहः कर्तव्यः. श्रवणा इत्यस्मात् शब्दात् ठकः पक्षे श्रावणिकः इति तत्र रूपं भवति. अणः पक्षे श्रावणः इति रूपं भवति, साक्षात् फाल्गुनिकः फाल्गुनः इतिवत्. ततः तृतीयं शब्दं पश्यन्तः स्मः वयं सूत्रे, कार्तिकी. तर्हि कथं विग्रहः? कार्तिकी पौर्णमासी अस्मिन् मासे, सः मासः. तत्र कार्तिकी इत्यस्मात् शब्दात् ठक् प्रत्ययः यस्मिन् पक्षे भवति तत्र कार्तिक ठक् ठक् ठस्य इकादेशः. ईलोपः कार्तिक इ कार्तिक इक कार्तिकिकः. विशिष्टः प्रयोगः अस्ति एषः अपि. अवगतं खलु? कार्तिकी पौर्णमासी यस्मिन् सः मासः कार्तिकिकः मासः. कार्तिकीका कार्तिकनक्षत्रेण युक्तः कालः यस्याः, सा कार्तिकी पौर्णमासी, एवं खलु उच्यते. फाल्गुनीका फल्गुन नक्षत्रेण युक्तः कालः यस्याः, सा फाल्गुनी एवं श्रवणा. तस्य च सर्वस्यापि अर्थं वयं जानीमः. अतः प्रकृते कार्तिकिकः कार्तिकः इत्यत्र कार्तिकी पौर्णमासी यस्मिन् मासे सः मासः कार्तिकिकः. पक्षे अण यत्र भवति तत्र कार्तिकी इत्यस्मात् शब्दात् अणि सति आदिवृद्ध्यादिकं कृत्वा कार्तिकः इति प्रयोगः सिद्धः भवति. सम्यक्. अग्रिमः प्रयोगः कः? चैत्रिकः चैत्रः इत्युच्यते. तर्हि कथं विग्रहः? चैत्री
पौर्णमासी यस्मिन् मासे सः मासः चैत्रिकः अथवा चैत्रः मासः। एवं खलु चैत्री च इति च प्रयोगः कथं सिद्ध्यति स्मरन्तु नक्षत्रेण युक्तः कालः। तत्र चित्रानक्षत्रेण युक्तः कालः यस्याः पौर्णमास्याः सा पौर्णमासी चैत्री पौर्णमासी इत्युच्यते। अतः तत्र चित्रा इक नैव चैत्री इति रूपं सिद्ध्यति। तर्हि चैत्री इत्यस्मात् चैत्री पौर्णमासी नाम चित्रानक्षत्रेण युक्तः कालः यस्याः अथवा यस्यां सा पौर्णमासी चैत्री। चैत्री पौर्णमासी यस्मिन् मासे सः मासः चैत्रिकः अथवा चैत्रः मासः। एवं खलु। अतः तत्र चैत्री इत्यस्मात् शब्दात् ठकः पक्षे चैत्री ठक् चैत्री इक् चैत्र इक् चैत्रिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति चैत्रिकः इति रूपं सिद्ध्यति पक्षे। तत्र चैत्रः इति प्रयोगोऽपि भवति इत्यर्थः। अणः पक्षे यतः पक्षे अण् भवति इत्यपि उक्तं यतः विभाषा कार्यम् उच्यमानं वर्तते तत्र एतेन सूत्रेण इत्यतः। भवतु नाम इति इमानि उदाहरणानि क्रमशः विभाषाफालूनि श्रवणाकार्तिकी चैत्रीभ्यः इति सूत्रस्य अस्माभिः दृष्टानि। सम्यक्। एवं तर्हि इतः भिन्नानि यानि नक्षत्राणि सन्ति तेभ्यः तु विभाषा न, तेभ्यः तु नित्यतया एव ठक् केन न तेभ्यः तु अणैव केन सास्मिन् पौर्णमासीति इत्यनेन। एवं खलु। अतः पौषी इत्यस्मात् अस्माभिः पौषो मासः इति साधितम्। अतः एवं रीत्या तत्र कर्तव्यः विवेकः। नाम परिगणिताः याः पौर्णमास्याः तेभ्यः विकल्पेन ठक् अणपि, याः न परिगणिताः अत्र ठग् विदुः तत्र तु उत्सर्गतया अण एव सर्वत्र भविष्यति। यथा अहं कथयामि रोहिणी नक्षत्रेण युक्तः मासः नैव रोहिणी नक्षत्रेण युक्ता पौर्णमासी नक्षत्रेण युक्तः कालः इत्यनेन अण रौहिणी इति खलु भविष्यति। तर्हि रौहिणी पौर्णमासी यस्मिन् मासे सः मासः रौहिणः मासः इति तत्र अन्येभ्यः नक्षत्रेभ्यः अपि अस्माभिः व्यवस्था ज्ञातव्या इति विशेषः कश्चन प्रकृते वर्तते। समीचीनम्। एवञ्च एतत् सूत्रगतः विशेषः अपि सम्पन्नतां गतः। इदानीं वयम् अग्रिमं सूत्रं पठामः। व्याख्याता किं कथयति पश्यन्तु इति युक्ताद्यर्थकाः नाम एतावता ते नक्षत्रेण युक्तः कालः इत्यतः आरभ्य केचन युक्ताद्यर्थाः केचन अत्र एतावत्पर्यन्तम् अस्माभिः पठिताः। तत्र नक्षत्रेण युक्तः कालः संस्कृतं भक्षाः इत्यादयः अर्थाः तत्रोद्धृतमत्रेभ्यः इत्यादयः अर्थाः अस्माभिः दृष्टाः एव खलु। अतः ते एतावता सम्पन्नाः सञ्जाताः, तेषां सम्पन्नता अत्र अभूत्। एवं खलु। अतः एतेन भवतां स्पष्टता अधुना जायमाना स्यात् यत् प्रकरणस्य आरम्भे लेखनदोषवशात् तत्र प्रकरणमिति यद् नामकरणं जातं वर्तते तद् नामकरणं नैव युज्यते। यथा चातुरर्थिकाः प्रत्ययाः तु अग्रे आगमिष्यन्ति, एते तु रक्ताद्यर्थकाः प्रत्ययाः वर्तन्ते। तत्र च कश्चन एक एव अर्थः नास्ति। यथा अपत्याधिकारे अपत्यार्थे एव भवति स्म। अत्र तु बहवः अर्थाः सन्ति। अतः तत्र
रक्तादि इति आदिशब्दः तत्र निवेशितः, नाम आदिशब्देन तत्र अन्येपि ते सर्वेपि अर्थाः गृहीताः भविष्यन्ति ये अस्मिन् प्रकरणे पठिताः वर्तन्ते, येषां च आदिः तत्र तेन रक्तं रागात् इति अर्थः भवति। आं चातुरर्थिकप्रकरणे तु तत्र आदिग्रहणं नास्ति, यतः चातुरर्थिकाः परिगणिताः एव वर्तन्ते, ते च चत्वारः भवन्ति, तेषां विषये च व्यवस्था अग्रे पठिष्यते। समीचीनम्। एवञ्च प्रकृते एषा काचित् विशिष्टा व्यवस्था एतावता अस्माभिः पठिता। इदानीम् अग्रिमः अर्थः अत्र कश्चन भवति आरब्धः। सः अर्थः अस्माभिः अस्ति पठनीयः। सः च अर्थः भवति तद् सूत्रेणैव ज्ञाप्यते इति कृत्वा अस्माभिः सूत्रमेव साक्षात् पठ्यते। सास्य देवता इति सूत्रस्य पदच्छेदं यदि कुर्मः तदा स्पष्टताः जायन्ते। सूत्रे प्रथमं पदं वर्तते सा, तच्च तद् इति दकारान्तसर्वनामशब्दस्य प्रथमाविभक्तेः एकवचनान्तं वर्तते। ततः अस्य इति शब्दः इदम् इति शब्दस्य तत्र षष्ठीविभक्तेः एकवचने वर्तते। ततः देवता इति प्रथमाविभक्तेः एकवचनान्तः प्रयोगः वर्तते। समीचीनम्। अत्र सूत्रे किं किम् अनुवर्तते तदस्ति द्रष्टव्यम्। तत्र सा इति प्रथमाविभक्तेः एकवचनं विग्रहः कृतः, परन्तु किं किम् अनुवर्तते। अस्तु, समर्थानां प्रथमाद्वा इति लभ्यते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अत्र अनुवर्तते। किं कथयति व्याख्याता तद्द्रष्टव्यम्। कथयति अस्मिन् अर्थे प्रथमान्तात् अणादयः स्युः इत्यर्थः। कस्मिन् अर्थे? सा अस्य देवता अथवा सा देवता अस्य इत्यस्मिन् अर्थे। सा इति प्रथमासमर्थात् प्रातिपदिकात् अस्य इति षष्ठ्यर्थे यथा विहितं प्रत्ययः भवति इति अर्थः उच्यते। यत्तत् प्रथमासमर्थं देवता चेत् सा भवति इति, नाम तदेव तत्र देवता यत् प्रथमासमर्थनं प्रथमान्तं यत् प्रातिपदिकं भविष्यति तत् प्रथमान्तं प्रातिपदिकं यस्मात् प्रत्ययः कर्तव्यः सः देवतावाचकः अपेक्षितः। सा देवता यस्य तस्मिन् अर्थे अत्र प्रत्ययः भविष्यति। तद् उदाहरणस्य रूपसिद्धिवेलायाम् इतोपि विषयः स्पष्टः भविष्यति। तत्र किं कथयति व्याख्याता पश्यन्तु। ऐन्द्रं हविरिति तत्र मूले उदाहरणं दत्तं। तत्र पश्यन्तु, मूले साक्षात् उदाहरणमेव दत्तं। सूत्रार्थः अविशेषान् नोक्तः, परन्तु अस्माभिः तु अवश्यं सूत्रार्थः कर्तव्यः, ज्ञातव्यः, बुद्धौ च स्थापनीयः। अतः सूत्रार्थविषये पूर्वम् उक्तमेव। किमुच्यते? तत्र कथयति इन्द्रो देवता अस्य इति ऐन्द्रं हविः। सम्यक्। देवता अस्ति, कः अस्ति? इन्द्रः अस्ति। अतः तस्मात् इन्द्र इति शब्दात् अस्य अस्ति इत्यस्मिन् अर्थे
परन्तु अस्य का अस्ति इति चेत् देवता अस्य अस्ति, सा अस्य, सास्य देवता इति खलु उक्तं। सा नाम तच्छब्दवाच्या अस्य नाम कस्यचन जनस्य देवता वर्तते इत्यस्मिन् अर्थे, एवं खलु। तर्हि तत्र इन्द्रो देवता अस्य इति विग्रहः कृतः एव, अतः इन्द्र इत्यस्मात् शब्दात् सास्य देवता इत्यस्मिन् अर्थे यथाविहितत्वात् उत्सर्गः अणप्रत्ययः एव प्राप्तः भवति। नाम सामान्येन विहितः अण, यस्य च परिधिः पूर्वं प्राग्दीव्यतोण् इत्येवम् उक्तः बद्धः आसीत्। अतः तत्र अणिसति प्रयोगः नाम तत्र इन्द्र अण आदिवृद्धि ऐन्द्र अ भत्वात् दृ इत्यत्र यः द्र इत्यत्र यः अ तस्य लोपः भवति, ऐन्द्र ऐन्द्र इति रूपं सिद्धं भवति। ततः सुप्रत्ययः सस्य ऋत्वे विसर्गसति ऐन्द्रः इति नैव सु अं पूर्वरूपं नपुंसकलिङ्गे अस्माभिः साध्यमानमस्ति खलु। अतः किम् अस्ति ऐन्द्रम् इति चेत् हविः। यथा च वयं जानीमः एव तद्धितप्रकरणे निष्पन्नाः प्रयोगाः तत्र विशेषणत्वेन उपतिष्ठन्ते, अर्थात् विशेषणानि भवन्ति। तद्धितप्रत्ययैः निष्पन्नाः प्रयोगाः ये भवन्ति ते नाम निश्चयेन विशेष्यपदं तेषां किमपि भवति। तद्वदत्रापि वर्तते ऐन्द्रं हविः, अर्थात् तत्र इदं हविः यद्वर्तते तद् हविः ऐन्द्रं वर्तते, नाम अस्य हविषः देवता इन्द्रः वर्तते, अतः इदं हविः ऐन्द्रं वर्तते इत्यर्थः। हविः नाम हवनीयः पदार्थः, नाम येन यागवेलायां यागे पुरोडाशादिकम् अथवा चरु ओदनादिकम् अथवा यवगुडतिलादिभिः सम्मिश्रितः सुगन्धितः औषधिभिश्च मिश्रितः सुगन्धितपदार्थविशेषः यः तत्र समर्प्यते सः इत्यर्थः। समीचीनम्। एवञ्च तत्र एकः प्रयोगः अस्माभिः साधितम्। अग्रे प्रयोगं वदति पाशुपतं। तस्य विग्रहं कथयति व्याख्याता। पश्यन्तु, पशुपतिर्देवता अस्य इति विग्रहः। नाम यस्य देवता पशुपतिः अस्ति तत् किं पाशुपतं, किं हविः अथवा यत्किमपि तादृशं द्रव्यं वा पदार्थो वा। तत्र अग्रे बार्हस्पतम् इत्यपि खलु उदाहरणमस्ति। तर्हि कथं विग्रहः? बृहस्पतिः देवता अस्य हविषः बार्हस्पत्यं हविः। किमर्थं पाशुपतम् इत्यत्र अण अस्ति, किमर्थं बार्हस्पत्यम् इत्यत्र च ण्यप्रत्ययः अस्ति स्मरन्ति? उत्सर्गप्रत्ययः कश्चन पठितः आसीत् अस्माभिः, किं तत्र अश्वपत्यादिभ्यश्च, पत्यन्तत्वात् अश्वपत्यादिभ्यश्च इत्यनेन अणप्रत्ययः प्राप्तः भवति। नैव, पत्यन्तत्वात् दित्यदित्यादित्यपत्युत्तरपदान्यः इत्यस्मात् ण्यप्रत्ययः प्राप्तः भवति, परन्तु ण्यस्य अपवादोऽपि पठितः अस्माभिः। कः? अण। स च कः? तत्र अश्वपत्यादिभ्यश्च इत्यनेन अश्वपत्यादिगणे अयं शब्दः पठितः वर्तते। कः? पशुपतिशब्दः। अतः अस्मात् पत्यन्तलक्षणः ण्यप्रत्ययः न भवति, अपि तु अण एव भवति। अतः पाशुपतम् इति रूपं सिद्ध्यति।
समीचीनं। पक्षे बार्हस्पतम् इत्यपि भवति, तत्र बृहस्पति इत्यस्मात् नैव पक्षे, तत्र द्वितीयः एषः प्रयोगः। पक्षे पक्षे इत्यादिकं किमपि नास्ति। पशुपतिशब्दात् अणेव न तु ण्यप्रत्ययः, ण्यस्य अणाबाधत्वात्। सम्यक्। कुतः? अश्वपत्यादिभ्यश्च इति सूत्रारम्भात्। आम्, सामान्य उत्सर्गतया यः विहितः अण् तस्य तु ण्य इत्येव अपवादः, परन्तु विशेषतः विहितः यदि अण् तर्हि सः ण्यस्य अपवादः भवति इति अयं विषयः अस्माभिः तत्र अपत्यादिविकारान्तार्थसाधारणप्रत्ययपठनवेलायां प्रथमे प्रकरणे आरम्भे एव पठितमासीत् इति भवन्तः स्मरेयुः। सम्यक्। इदानीम् अग्रे बार्हस्पत्यम् इत्युच्यते। तर्हि बृहस्पतिः देवता अस्य इति बार्हस्पत्यम् इत्युच्यते। तर्हि कथं बार्हस्पत्यम् इति चेत् बृहस्पतिशब्दः पत्युत्तरः वर्तते, एवं खलु? अथवा पत्युत्तरपदत्वं बृहस्पति इति शब्दस्य वर्तते, एवं खलु? तर्हि पत्युत्तरपदत्वं यदि अस्य वर्तते तर्हि अत्र दित्यदित्यादित्यपत्युत्तरपदान्यः इत्यस्मात् ण्यप्रत्ययः भवति प्रकृते अर्थे। अण् तु न भवति। कुतः? यतः बृहस्पतिशब्दः अश्वपत्यादिगणे न पठितः, अतः प्रकृते बृहस्पति ण्य आदिवृद्धिः, बार्हस्पति य भत्वात् इलोपः, बार्हस्पत्य सुप्रत्ययः सस्यरूपत्वे विसर्गति बार्हस्पत्यम् इति रूपं भवति सिद्धम्। समीचीनम्। एवञ्च तत्र कश्चन विचारः अस्ति अत्र सैद्धान्तिकः। सः विचारः अग्रे इदानीम् अस्माभिः पठनीयः वर्तते, श्रोतव्यः वर्तते। तत्र कथयति, ननु इत्यतः पश्यन्तु व्याख्यातारं पूर्वपक्षं, नाम अवतरणिकां पश्यामः। ननु देवताशब्दस्य लोकप्रसिद्धजातिविशेषवाचकत्वे पितरो देवता अस्य पितृम् इत्याद्यनुपपन्नम् इत्यतः। नाम देवता इति शब्दः यः वर्तते सः लोकप्रसिद्धजातिविशेषवाचकत्वं भजते। कः? देवता। जातिविशेषवाचकत्वं वर्तते, लोके प्रसिद्धिः तथा वर्तते। तर्हि तत्र उच्यते पितरः देवता अस्य इति पित्र्यम् इत्यादि उदाहरणं तर्हि न स्यात्। कथयति इत्यादि अनुपपन्नम् इति। अग्रे अचिरेण एव अस्माभिः एकं सूत्रं पठिष्यते। सास्य देवता इत्यस्मिन् अर्थे एव वायुवृतुविदृषसो यत् इति एकं पठिष्यते सूत्रम्, एवं खलु? तर्हि तत्रापि तदेव पितरः देवता अस्य अथवा पिता देवता यस्य इत्यस्मिन् अर्थे पित्र्यम् इति रूपम् अग्रे साधयिष्यते। तर्हि तानि रूपाणि कथं? यतः देवताशब्दस्य तु प्रसिद्धिः लोके जातिविशेषवाचकत्वे वर्तते। नाम एषः देवता इति, देवत्वं यस्मिन् भवति सः देवता कश्चन इति उच्यते। सः इन्द्रः वा, अग्निः वा, वायुः वा, एवं तत्र उच्यते। तर्हि नाम पित्र्यम् इत्यादीनि रूपाणि न स्युः इति उच्यते। अतः तत्र देवता इत्यस्य अपेक्षितं, नाम देवता इत्यस्य शब्दस्य अपेक्षितं सर्वप्रसङ्गौचितं, सर्वप्रसङ्गयुक्तियुक्तम् अथवा सर्वस्मै प्रसङ्गाय युक्तः अर्थः, तत्र युक्तः अर्थः अत्र देवताशब्दस्य मूले एव उच्यमानः वर्तते। किमुच्यते मूले? त्यज्यमानद्रव्ये उद्देश्यविशेषो देवतेति। मूले पश्यन्तु किमुक्तं? त्यज्यमानद्रव्ये उद्देश्यविशेषो देवता
इति। मन्त्रस्तुत्या च, मन्त्रस्तुत्या इत्यस्य तत्र अर्थः पश्चात् द्रक्ष्यते। आदौ एतावान् विषयः यः मूले उक्तः तस्य एतावतः व्याख्या कर्तव्या। कः विषयः उक्तः? त्यज्यमानद्रव्ये उद्देश्यविशेषो देवता इत्युक्तं खलु। तस्य अर्थः उच्यते, नाम हविशेषं ऋत्विग्भ्यो ददाति, विप्राय ददाति इत्यादौ ऋत्विग्विप्रादेः देवतात्वव्यावृत्तये विशेषग्रहणम् इति। मूले उक्तं खलु, किं पश्यन्तु, त्यज्यमानद्रव्ये उद्देश्यविशेषो देवता, नाम यः द्रव्यः अस्माभिः त्यज्यमानः वर्तते, नाम समर्प्यमाणः वर्तते, यस्य द्रव्यस्य समर्पणं क्रियते, तादृशस्य द्रव्यस्य उद्देश्यविशेषः, नाम उद्देश्यं किम् अस्ति? यथा वायुः देवता अस्ति, वायवे अस्माभिः द्रव्यं दातव्यम् अस्ति, तर्हि द्रव्यं त्यज्यमानम् अस्ति। क्व? अग्नौ त्यज्यमानम् अस्ति। तर्हि किमर्थं त्यज्यमानम् अस्ति? तस्य विशेषः कः? नाम कमुद्दिश्य सः तत् द्रव्यम् अस्माभिः अग्नौ परित्यज्यमानं वर्तते इति चेत् वायुम् उद्दिश्य, वाक्यं देवम् उद्दिश्य इति तस्य वाक्यस्य अर्थं बुद्धौ संस्थाप्य व्याख्यायां पश्यन्तु किं कथयन् अस्ति। तत्र दृष्टिः कर्तव्या। किं कथयति? हविशेषं ऋत्विग्भ्यः ददाति इति किञ्चन वाक्यं, नाम हविः पदार्थः यः, तस्य शेषः यः अवशिष्टः, सः ऋत्विग्भ्यः ददाति, अपि च विप्रायगान् ददाति इत्यादि वाक्येषु ऋत्विग् विप्रादेः, नाम प्रथमे वाक्ये ऋत्विजः ये सन्ति, द्वितीयवाक्ये च विप्रः यः वर्तते, ऋत्विग् विप्रादेः देवतात्वव्यावृत्तये विशेषग्रहणं, नाम अनयोः अपि देवतात्वं न भवतु, एतदर्थं तत्र लक्षणे विशेषशब्दः उक्तः। यल्लक्षणं मूले उच्यमानं वर्तते, कस्य? देवता इत्यस्य। किमुच्यते? त्यज्यमानद्रव्ये उद्देश्यविशेषो देवता इति, नाम समर्प्यमाणस्य द्रव्यस्य तत्र उद्देश्यविशेषः यः अस्ति, नाम यम् उद्दिश्य वयं पदार्थसमर्पणम् अथवा पदार्थत्यागम् अग्न्यादिषु कुर्मः, सः देवता भवति इति। एवं खलु। अतः विशेषग्रहणं नाम सः विशिष्टः कश्चन भवति इत्यर्थः। ऋत्विजाम् अपि च तत्र ऋत्विजाम् अपि च विप्रादिनाम् अपेक्षया अपि विशेषः भवति इति एतदर्थम् एतद् वक्तुं तत्र विशेषग्रहणं कृतम् इत्यर्थः। अग्रे उच्यते त्यज्यमानहविस्साध्यः अस्मदाद्यप्रत्यक्षः यस्तृप्त्याद्युपकारः तदाश्रयो देवतेति वाच्यम् इति। नाम यल्लक्षणम् उक्तं तस्य इतोपि तत्र सरलतया स्पष्टीकरणं कुर्वन् कथयति। किं कथयति पश्यन्तु। त्यज्यमानहविस्साध्यः, अस्माभिः यः हविः, यत् हविः नाम अग्नौ यः उत्तमः पदार्थः स्थाप्यते, तत्साध्यः, तद्वारा यः साध्यते, यस्य साधना क्रियते, हविस्साध्यः अस्मदाद्यप्रत्यक्षः, नाम वयं ये स्मः तेषाम् अप्रत्यक्षः तत्र भवति। कः? यस्तृप्त्याद्युपकारः, तेन सः देवता तृप्तः भवति। तस्य तृप्तिश्च अस्माकं प्रत्यक्षा न भवति, वयं प्रत्यक्षतया द्रष्टुं न शक्नुमः। तादृशी या तृप्तिः भवति खलु। यथा वायुः अस्ति, तस्य वायोः कृते वयं किमपि पदार्थम् अग्निमाध्यमेन समर्पयामः, तेन सह वायुः तृप्तः भवति। तृप्तः नाम तत्र बहवः अर्थाः भवितुम् अर्हन्ति।
तस्य वायोः स्वच्छीकरणं भवति, सः वायुः शुद्धः भवति, अस्माकं कृते उपकारकः भवति। एवं रीत्या तस्य आश्रयः यः भवति अथवा या भवति सा देवता इत्युच्यते। वायुवादयः। एतां पङ्क्तिम् आदाय पुनः अग्रिमपाठे वयं समन्वयनं कुर्मः। ततः इतोपि एकः प्रकारः अत्र देवता इत्यस्य उक्तः वर्तते। तं प्रकारं पुरस्कृत्य वयं तत्र अग्रिमेषु विषयेषु प्रविष्टाः भविष्यामः। अद्य तावत् एतावानेव विषयः भवतु। सास्य देवता इति सूत्रस्थः विचारः इतोपि कर्तव्यः अस्ति। अर्थगतः विचारः, देवता नाम कः, तद्गतः विचारः, तद् वयम् अग्रिमपाठे करिष्यामः। पाठं तावत् अत्रैव उपसंहरामः। मङ्गलं क्रियते मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च तत्र अस्माकं रक्ताद्यर्थकप्रकरणस्य एषः 8मः पाठः सम्पन्नतां गतः।